सप्तत्रिंशः सर्गः सीताप्रत्ययानयनानौचित्यम्। सीता तद्वचनम् श्रुत्वा पूर्णचन्द्रनिभानना हनूमन्तमुवाचेदम् धर्मार्थसहितम् वचः। अमृतम् विषसंसृष्टम् त्वया वानरभाषितम्। यच्च नान्यमना रामो यच्च शोकपरायणः। ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे। रज्ज्वेव पुरुषम् बद्ध्वा कृतान्तः परिकर्षति। विधिर्नूनमसंहार्यः प्राणिनाम् प्लवगोत्तमा। सौमित्रिम् माम् च रामम् च व्यसनैः पश्य मोहितान्। शोकस्यास्य कदा पारम् राघवोऽधिगमिष्यति। प्लवमानः परिश्रान्तो हतनौ सागरे यथा। राक्षसानाम् वधम् कृत्वा सूदयित्वा च रावणम्। लङ्कामुन्मूलिताम् कृत्वा कदा द्रक्ष्यति माम् पतिः। स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते। अयम् संवत्सरः कालः तावद्धि मम जीवितम्। वर्तते दशमो मासो द्वौ तु शेषौ प्लवङ्गमा। रावणेन नृशंसेन समयो यः कृतो मम। विभीषणेन च भ्रात्रा मम निर्यातनम् प्रति। अनुनीतप्रयत्नेन न च तत्कुरुते मतिम्। मम प्रतिप्रदानम् हि रावणस्य न रोचते। रावणम् मार्गते सङ्ख्ये मृत्युकालवशम् गतम्। ज्येष्ठा कन्यानला नाम विभीषणसुता कपे। तया मेमेदमाख्यातम् मात्रा प्रहितया स्वयम्। आशंसेयम् हरिश्रेष्ठ क्षिप्रम् माम् प्राप्स्यते पतिः। अन्तरात्मा हि मे शुद्धः तस्मिंश्च बहवो गुणाः। उत्साहः पौरुषम् सत्त्वम् आनृशंस्यम् कृतज्ञता। विक्रमश्च प्रभावश्च सन्ति वानरराघवे। 14 सहस्राणि राक्षसानाम् जघानयः। जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नोद्विजेत्। न स शक्यस्तुलयितुम् व्यसनैः पुरुषर्षभः। अहम् तस्य प्रभावज्ञा शक्रस्येव पुलोमजा। शरजालांशुमां शूरः कपे रामदिवाकरः। शत्रुरक्षोमयम् तोयम् उपशोषम् नयिष्यति। इति सञ्जल्पमानाम् ताम् रामार्थे शोककर्षिताम्। अश्रुसम्पूर्णनयनाम् उवाच वचनम् कपिः। श्रुत्वैव तु वचो मह्यम् क्षिप्रमेष्यति राघवः। चमूम् प्रकर्षन् महतीम् हरिवृक्षगणसङ्कुलात्। अथवा मोचयिष्यामि त्वामद्यैव वरानने। अस्माद्दुःखादुपारोह मम पृष्ठमनिन्दिते। त्वाम् तु पृष्ठगताम् कृत्वा सन्तरिष्यामि सागरम्। शक्तिरस्ति हि मे वोढुम् लङ्कामपि स रावणाम्। अहम् प्रस्रवणस्थाय राघवायाद्य मैथिली। प्रापयिष्यामि शक्राय हव्यम् हुतमिवानलः। द्रक्ष्यस्यद्यैव वैदेही राघवम् सह लक्ष्मणम्। व्यवसाय समायुक्तम् विष्णुम् दैत्यवधे यथा। त्वद्दर्शनकृतोत्साहम् आश्रमस्थम् महाबलम्। पुरन्दरमिवासीनम् नगराजस्य मूर्धनि। पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभने। योगमन्विच्छ रामेण शशाङ्केनेव रोहिणी। कथयन्तीव चन्द्रेण सङ्गमिष्यसि रोहिणी। मत्पृष्ठमधिरोहत्वम् तराकाशे महार्णवम्। न हि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गने। अनुगन्तुम् गतिम् शक्ताः सर्वे लङ्कानिवासिनः। यथैवाहमिह प्राप्तः
तथैवाहमसंशयम् यास्यामि पश्य वैदेही त्वामुद्यम्य विहायसम् मैथिली तु हरिश्रेष्ठात् श्रुत्वा वचनमद्भुतम् हर्षविस्मित सर्वाङ्गी हनूमन्तम् अथाब्रवीत् हनुमन् दूरमध्वानम् कथम् माम् वोढुमिच्छसि तदेव खलु ते मन्ये कपित्वम् हरियूथप कथम् वाल्पशरीरस्थम् मामितो नेतुमिच्छसि सकाशम् मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभा सीताया वचनम् श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवम् परिभवम् कृतम् न मे जानाति सत्त्वम् वा प्रभावम् वासिते क्षणा तस्मात् पश्यतु वैदेही यद्रूपम् मम कामतः इति सञ्चिन्त्य हनुमांस्तदा प्लवगसत्तमः दर्शयामास वैदेह्याः स्वम् रूपमरिमर्दनः स तस्मात् पादपाद्धीमान् आप्लुत्य प्लवगर्षभः ततो वर्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्दरसंकाशो बभौ दीप्तानलप्रभः अग्रतो व्यवतस्थे च सीताया वानरोत्तमः हरिः पर्वतशङ्काशः ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनको भीमो वैदेहीमिदमब्रवीत् स पर्वतवनोद्देशाम् साटप्राकारतोरणाम् लङ्कामिमाम् सनाथाम् वा नयितुम् शक्तिरस्ति मे तदवस्थाप्यताम् बुद्धिः अलम् देवि विकाङ्क्षया विषेकम् कुरु वैदेही राघवम् सह लक्ष्मणम् तम् दृष्ट्वा चलसङ्काशम् उवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरसंसुतम् तव सत्त्वम् बलम् चैव विजानामि महाकपे वायोरिव गतिम् चापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतोऽन्यः कथम् चेमाम् भूमिमागन्तुमर्हति उदधेरप्रमेयस्य पारम् वानरपुङ्गवा जानामि गमने शक्तिम् नयने चापि ते मम अवश्यम् सम्प्रधार्याशु कार्यसिद्धिर्महात्मनः अयुक्तम् तु कपिश्रेष्ठ मम गन्तुम् त्वया नघ वायुवेगसवेगस्य वेगो माम् मोहयेत्तव अहमाकाशमापन्ना ह्यपर्युपरि सागरम् प्रपतेयम् हि ते पृष्ठात् भयाद्वेगेन गच्छतः पतिता सागरे चाहम् तिमिनक्रजशाकुले भवेयमाशु विवशा यादसामन्नमुत्तमम् न च शक्ष्ये त्वया सार्धम् गन्तुम् शत्रुविनाशन कलत्रवति सन्देहस्त्वय्यपि स्यात् असंशयः ह्रियमाणाम् तु माम् दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुरादिष्टा रावणेन दुरात्मना तैस्त्वम् परिवृतः शूरैः शूलमुद्गरपाणिभिः भवेस्त्वम् संशयम् प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्योम्नि राक्षसास्त्वम् निरायुधः कथम् शक्ष्यसि संयातुम् माम् चैव परिरक्षितुम् युध्यमानस्य रक्षोभिः तव तैः क्रूरकर्मभिः प्रपतेयम् हि ते पृष्ठात् भयार्ता कपिसत्तमा अथ रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वाम् जयेयुः कपिसत्तमा अथवा युध्यमानस्य पतेयम् विमुखस्य ते पतिताम् च गृहीत्वा माम् नयेयुः पापराक्षसाः माम् वा हरेयुस्त्वद्धस्तात् विषयेरुरथापि वा अव्यवस्थौ हि दृश्येते युद्धे जयपराजयौ अहम् वापि विपद्येय रक्षोभिरभितर्जिता
त्वत्प्रयत्नो हरिश्रेष्ठ भवेन्निष्फल एव तु कामम् त्वमसि पर्याप्तो निहन्तुम् सर्वराक्षसान् राघवस्य यशो हीयेत् त्वया शस्तैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयुः संवृते हि माम् यत्र ते नाभिजानीयुः हरयो नापि राघवो आरम्भस्तु मदर्थोऽयम् ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तम् राघवस्य महात्मनः भ्रातॄणाम् च महाबाहो तव राजकुलस्य च तौ निराशो मदर्थम् तु शोकसन्तापकर्षितौ सह सर्वर्क्षहरिभिः चक्षत प्राणसङ्ग्रहम् भर्तृभक्तिम् पुरस्कृत्य रामादन्यस्य वानरा न स्पृशामि शरीरम् तु पुंसो वानरपुङ्गवा यदहम् गात्रसंस्पर्शम् रावणस्य बलाद्गता अनीशा किम् करिष्यामि विनाथा विवशासति यदि रामो दशग्रीवम् इह हत्वा स बान्धवम् मामितो गृह्य गच्छेत तत्तस्य सदृशम् भवेत् श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्षतम् सम्यति चित्रकार्मुकम् महाबलम् वासव तुल्यविक्रमम् सलक्ष्मणम् को विषहेत राघवम् हुताशनम् दीप्तमिवानिलेरितम् सलक्ष्मणम् राघवमाजिमर्दनम् दिशागजम् मत्तमिव व्यवस्थितम् सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमम् शरार्चिषम् समे हरिश्रेष्ठ सलक्ष्मणम् पतिम् सयूथपम् क्षिप्रमिहोपपादय चिराय रामम् प्रतिशोककर्षिताम् कुरुष्व माम् वानरमुख्यहर्षिताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे सीताप्रत्यानयनानौचित्यम् नाम 37 सर्गः।